द्वितीय स्कंदः अथ तृतीयोऽध्यायः. थर्ड चैप्टर फ्रॉम श्लोका 1. श्रीशुक उवाच श्रीशुक उवाच श्रीशुक उवाच एवमेतन्निगदितं पृष्टवान् यद्भवान् मम एवमेतन्निगदितं पृष्टवान् यत् भवान् मम एतमेतन्निगदितं पृष्टवान् यत् भवान् मम प्रणम्यन्म्रियमाणानां मनुष्येषु मनीषिणाम् नृणाम्यन् प्रियमाणानां मनुष्येषु मनीषिणां नृणाम्यन् प्रियमाणानां मनुष्येषु मनीषिणां श्रीशुक उवाच एवमेतन्निगदितं पृष्टवान् यत् भवान् मम नृणाम्यन् म्रियमाणानां मनुष्येषु मनीषिणाम् ब्रह्मवर्चसकामस्तु यजेत ब्रह्मणस्पतिम् इंद्रम् इंद्रियकामस्तु प्रजाकामः प्रजापति देवी मायां तु श्रीकामः तेजस्कामो विभावसुम् देवी मायां तु श्रीकामः तेजस्कामो विभावसुम् देवी मायां तु श्रीकामः तेजस्कामो विभावसुम् वसुकामो वसून् रुद्रान् वीर्यकामोऽथ वीर्यवान् वसुकामो वसून् रुद्रान् वीर्यकामोऽथ वसुकामो वसून् रुद्रान् वीर्यकामोऽथ वीर्यवान् देवी मायां तु श्रीकामः तेजस्कामो विभावसु वसुकामो वसून् रुद्रान् वीर्यकामोऽथ वीर्यवान् अन्नाद्यकामस्वदितिम् स्वर्गकामोदिते सुतान् विश्वान् देवान् राज्यकामः साध्यान् संसाधको विशाम् आयुष्कामोऽश्विनौ देवौ पुष्टिकामहिलां यजेत् आयुष्कामोऽश्विनौ देवौ पुष्टिकामहिलां यजेत् आयुष्कामोऽश्विनौ देवौ पुष्टिकामहिलां यजेत् प्रतिष्ठा कामपुरुषः रोदसी लोकमातरौ प्रतिष्ठा कामः पुरुषः रोदसी लोकमातरौ प्रतिष्ठा कामः पुरुषः रोदसी लोकमातरौ आयुष्कामोऽश्विनौ देवौ पुष्टिकामहिलां यजेत् प्रतिष्ठा कामः पुरुषः रोदसी लोकमातरौ रूपाभिकामो गन्धर्वान् स्त्रीकामोऽप्सरस ऊर्वशी आधिपत्यकामः सर्वेषां यजेत परमेष्टिनम्
यज्ञं यजेद्यशस्कामः कोशकामः प्रचेतसम् यज्ञं यजेत्यशस्कामः कोशकामः प्रचेदसं यज्ञं यजेत्यशस्कामः कोशकामः प्रचेदसं विद्याकामस्तु गिरिशं दाम्पत्यार्थ उमां सतीम् विद्याकामस्तु गिरिशं दाम्पत्यार्थ उपां सतीं विद्याकामस्तु गिरिशं दाम्पत्यार्थ उमां सतीं यज्ञं यजेत्यशस्कामः कोशकामः प्रचेदसं विद्याकामस्तु गिरिशं दाम्पत्यार्थ उमां सतीम् धर्मार्थ उत्तमश्लोकम् तन्तुं तन्वन् पितॄन् यजेत् रक्षाकामः पुण्यजनान् ओजस्कामो मरुद्गणान् राज्यकामो मनुदेवान् निर्रतिं त्वभिचरन् यजेत राज्यकामो मनोन् देवान् निर्हृदिं त्वविचरन् यजेदे राज्यकामो तनून् देवान् निर्हृदिं त्वविचरन् यजेदे कामकामो यजेत् सोमम् अकामः पुरुषं परम् कामकामो यजेत् सोमम् अकामः पुरुषं परम् कामकामो यजेत् सोमम् अकामः पुरुषं परम् राज्यकामो तनून् देवान् निर्हृदिं त्वविचरन् यजेदे कामकामो यजेत् सोमम् अकामः पुरुषं परम् अकामः सर्वकामो वा मोक्षकामौ उदारधीः तीव्रेण भक्तियोगेन यजेत पुरुषं परम् अकामः सर्वकामो वा मोक्षकामो उदारधीः तीव्रेण भक्तियोगेन यजेत पुरुषं परम् एतावानेव यजताम् इह निःश्रेयसोदयः एतावानेन यजताम् इह निःश्रेयसोदयः एतावानेन यजताम् इह निःश्रेयसोदयः भगवती अचलो भावः यद्भागवत संगतः भगवती अचलो भावः यद्भागवत संगतः भगवती अचलो भावः यद्भागवत संगतः एतावानेन यजताम् इह निःश्रेयसोदयः भगवती अचलो अचलो भावः भगवती अचलो भावः यद्भागवत संगतः
ज्ञानं यदा प्रतिनिवृत्तगुणोर्मिचक्रम् आत्मप्रसाद उत यत्र गुणेष्वसङ्गः कैवल्यसम्मतपतस्त्वत भक्तियोगः को निर्वृतो हरिकथासुरतिं न कुर्यात् शौनक उवाच शौनक उवाच इत्यभिव्याहृतं राजा निशम्य भरतर्षभः इत्यभिव्याहृतं राजा निशम्य भरतर्षभः इत्यभिव्याहृतं राजा निशम्य भरतर्षभः किमन्यत् पृष्टवान् भूयः वैयास किं ऋषिं कविम् किमन्यत् पृष्टवान् भूयः वैयास किं ऋषिं कविम् किमन्यत् पृष्टवान् भूयः वैयास किं ऋषिं कविम् शौनक उवाच इत्यभिव्याहृतं राजा निशम्य भरतर्षभः किमन्यत् पृष्टवान् भूयः वैयास किं ऋषिं कविम् एतत् शुश्रूषतां विद्वन् सूतनोऽर्हसि भाषितुम् तथा हरिकथोदर्काः सतां स्युः सदसि ध्रुवम् तवै भागवतो राजा पाण्डवेयो महारथः तवै भागवतो राजा पाण्डवेयो महारथः सवै भागवतो राजा पाण्डवेयो महारथः बालक्रीडनकै क्रीडन् कृष्णक्रीडां य आददे बालक्रीडनकै क्रीडन् कृष्णक्रीडां व्याददे बालक्रीडनकै क्रीडन् कृष्णक्रीडां व्याददे स वै भागवतो राजा पाण्डवेयो महारथः बालक्रीडनकै क्रीडन् कृष्णक्रीडां व्याददे वैयासकिश्च भगवान् वासुदेवपरायणः उरुगाय गुणोदाराः सतां स्युर्हि समागमे वैयासिकश्च भगवान् वासुदेवपरायणः
आयुर्हरति वै पुंसाम् उद्यन्नस्तं च यन्नसौ आयुर्हरति वै पुंसाम् उद्यन्नस्तं च यन्नसौ आयुर्हरति वै पुंसाम् उद्यन्नस्तं च सन्नतौ यन्नसौ तस्यर्थे यक्षणो नीत उत्तमश्लोकवार्तया तस्यर्थे यक्षणो वीद उत्तमश्लोकवार्तया तस्यर्थे यक्षणो वीद उत्तमश्लोकवार्तया आयुर्हरति वै पुंसाम् उद्यन्नस्तं च यन्नसौ तस्यर्थे यक्षणो वीद उत्तमश्लोकवार्तया तरव किं न जीवन्ति वस्त्रा किं न श्वसन्त्युत न खादन्ति न मेहन्ति किं ग्राम पशवो परे श्वविद्वराहोष्ट्रखरैः संस्तुतः पुरुषः पशुः श्वविद्वराहोष्ट्रखरैः संस्तुतः पुरुषः पशुः न यत्कर्णपथोपेतः जातु नाम गदाग्रजः बिलेबतोरुक्रम विक्रमान्ये बिलेवदोरुक्रम विक्रमान्ये बिलेवदोरुक्रम विक्रमान्ये न शृण्वदः कर्णपुटे नरस्य न शृण्वदः कर्णपुटे नरस्य न शृण्वदः कर्णपुटे नरस्य जिह्वा सती दार्दुरिके वसूत जिह्वा सदी धातुरिके वसूध जिह्वा सदी धातुरिके वसूध न चोपगायत्युरुगाय गाथाः न चोपगायत्युरुगाय गाताः न चोपगायत्युरुगाय गाताः न शृण्वन् विदेवदोरुक्रम विक्रमान्ये न शृण्वदः कर्णपुटे नरस्य जिह्वा सदी धातुरिके वसूद न चोपगायत्पुरुगाय गाताः भारः परं पट्टकिरीटजुष्टम् अप्युत्तमाङ्गं ननमे मुकुन्दम् शावोकरौ कुरुतः सपर्या हरेर्लसत्काञ्चन कङ्कणौ वा
हरेण सत्तां शरणं गणो वा हरेण सत्तां शरणं गणो वा परं मण्डलकिरीटदुष्टम् अत्युत्तमाङ्गं प्रणमे मुकुन्दम् श्रावणगणोऽनुसमर्या हरेण सत्तां शरणं गणो वा बर्हायिते ते नयने नराणाम् बर्हायिते ते नयते नराणाम् बर्हायिते ते नयने नराणाम् लिङ्गानि विष्णोर्न निरीक्षतो ये लिङ्गानि विष्णो न निरीक्षदो ये लिङ्गानि विष्णो न निरीक्षदो ये पादौ नृणां तौ द्रुमजन्मभाजौ पादो नृणां तौ द्रुमजन्मबाजौ पादो नृणां तौ द्रुमजन्मबाजौ क्षेत्राणि नानुव्रजतो हरेर्यौ क्षेत्राणि नानु व्रजतो हरेत्यौ क्षेत्राणि नानु व्रजतो हरेत्यौ बर्हायिते ते नयने नयने नराणाम् लिङ्गानि विष्णो न निरीक्षदो ये पादौ नृणान्तौ द्रुमजन्मबाजौ क्षेत्राणि नानु व्रजतो हरेत्यौ जीवच्च वो भागवताङ्घ्रिरेणु जीवच्छवो भागवताङ्घ्रिरेणु जीवच्छवो भागवताङ्घ्रिरेणु न जातु मर्त्योऽभिलभेत यस्तु न जातु मर्त्योऽभिलभेत यस्तु न जातु मर्त्योऽभिलभेत यस्तु श्रीविष्णुपद्यामनुजस्तुलस्याः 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 श्वसञ्च वो यस्तु न वेदगन्धम् श्वसच्छवो यस्तु न वेदगन्धम् श्वसच्छवो यस्तु न वेदगन्धम् जीवच्छवो भागवताङ्घ्रिरेणु न जातु मर्त्योऽभिलभेत यस्तु श्रीविष्णुपद्यामनुजस्तुलस्याः श्वसच्छवो यस्तु न वेदगन्धम् तदश्पसारं हृदयं बतेदम् तदश्वसारं हृदयं वदेदम् तदश्वसारं हृदयं पदेदम् तदश्वसारं हृदयं पदेदम् यद्गृह्यमाणैर्हरिनामधेयैः यत्कृत्यमानैर्हरिनामधेयैः यत्कृत्यमानैर्हरिनामधेयैः न विक्रियेतात यदा विकारः न विक्रियेतात यथा विकारः न विक्रियेतात यथा विकारः नेत्रे जलं गात्ररुहेषु हर्षः नेत्रे जलं गात्ररुगेषु हर्षः नेत्रे जलं गात्ररुगेषु हर्षः तदस्मसारं हृदयं वदेतं यत्कृत्यमानैर्हरिनामधेयैः न विक्रियेतात यथा विकारः नेत्रे जलं गात्ररुगेषु हर्षः अताभिदेह्यङ्गमनोनुकूलम् प्रभाषसे भागवतः प्रधानः यदाह वैयासकिरात्मविद्या विशारदो नृपतिं साधु पृष्टः श्रीमद्भागवते महापुराणे पारमहंस्यां
राघवेंद्र सद्गुरुनाथ महाराज महाराज की की जय।